श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। क्षेमकारिशतकं कविताजितकल्लोलिकन्याकान्तवक्षसे करुणाद्विगुणाढ्याय कमलानिधये नमः। अथ प्रथमः महाप्रासविहारः। श्रीलक्ष्मीसदने स्थितिं कलयते श्रीपक्षिराजायते। श्रीलक्ष्मी भगवद्विवाहविधये हेतुत्वमातस्तुषे। श्रीलक्ष्मी भगवत्सुवाहमनये वेदौघपूर्णात्मने। श्रीलक्ष्मी सदा नादिवाञ्छितवरान् सद्यः प्रदात्रे नमः। अमृतकलशसिन्धोरन्तरङ्गे शयानम् अमृतकलशसिन्धोः कन्यकामुद्वहन्तम् अमृतकलशसिन्धुं कञ्चिदं सेवहन्तम् अमृतकलशहस्तं भावये पक्षिराजम्। पाकशासनशिलामयाकृते पाकशासनसहोदरप्रिया पाकशासनदिशेह पक्षिणां पाकमस्य कवितासु कञ्चन। कलशजलधिकन्या गेहे लसन्तं कलशजलधिकन्या कान्तकान्तं वहन्तं कलशममृतपूर्णं हस्तपद्मे ददानं कलशजलधिकन्या वीचितं सन्नमामि। पद्मालयेति मधुरे कृतनित्यवासः पद्माभिराममधुनाशन क्लुप्तचित्तः पद्माभिजातशुभवाहन हंससेव्यः पद्मासितेक्षणनिभः परिपातु पत्री। जगन्मातुर्गेहे नगरतिलके पूर्णविभवे जगन्मातुर्गेहं भुजयुगलमध्यं निजमयं जगन्माता कृष्णाजिनपहितमाहोसकलयन् जगन्मानं दृष्ट्वा पतगपतिमानन्दमयते। आश्लेषा तारदेवान् यदि भयभरितान् सन्ततं कुर्वतस्तान् आश्लेषादात्मारद्वयकरलितादिमूलस्य पुंसः आश्लेषादुर्जातादिगतमहितानन्दयोगस्य वीन्दो आश्लेषं बुद्धिरेषा मम समधिगता मोहमंहो प्रयाति। कमलस्थितदेवतागृहे कमलश्रीहरिनेत्रवाहनं कमलं कलयन्तमाश्रये कमलश्रीकरसूतसोदरं पद्मं कर्णे वहति स भवान् पद्मनाभं ततांसे पद्मं कर्णे पतगनृपते तं महान्तं परस्मिन् पद्मागारस्त्वमिति यदत स्वानुरूपे पवित्रे पद्मागारे ननु पुरवरे सादरो वर्तसेऽस्मिन् कमटं करटिं च भक्षयन् कमलं हन्त सतां विवर्धयन् कमलालयभूषणं समे कमलाकान्तधरः करोतु शम्। सूरसं सरसिजालयवत्या सूरसं च तत एव जगत्यां सूरसन्नयनमन्त्रवहन्तं सूरसारथि सहोदरं भजे। पक्षीन्द्ररक्षेति वदन्ति लोकाः पक्षीन्द्र पश्येति वदन्ति केचित् पक्षीन्द्रलक्ष्मीकृतभक्तिभावः पक्षीकृतो रक्षसि भव्यशब्दः। अथ द्वितीयः प्रासविहारः। रक्षसस्तनुभवेन पातितं रक्षतस्तव तदा रघुद्वहं पक्षपातविभवोऽस्तु तादृशः स क्षणाय पतगेन्द्र मे सदा। शिलामयी ते तनुरत्नपक्षिन् कलापिकान्ता कवचोज्ज्वलेयं मलानि मन्नेत्तगतानि नित्यं विलासलेशेन विना करोतु। अंसाश्रयं कञ्चन कालमेघं कंसान्तकं रञ्जयतो निनादैः शंसास्पदं विक्रमवैखरी सा ध्वंसाय भूयादकसन्ततेर्नः। फणितिभिरमलाभिरुत्थिताङ्गः मणिरभिपातु स पक्षिणा मयं नः। गुणिवरपुरुषोत्तमस्य वाहः फणिरमणीयतानिरासः पक्षिराजभवमेक्षिगोचरः पक्षितोरगशुभक्षिताविह रक्षितानगमुनीश्वर प्रभो शिक्षितामि तदनूदितोत्तम। वरुणालयजागृहे स्थितं तरुणा स्वर्गसदां समक्रमम् अरुणावरजं तमाश्रये करुणापूरिता शुद्धमानसं मरुणा भवनामधारिणा गुरुणा तप्तममुं जनं वृषं वरुणालयजागृहेर्चितः करुणानिवृतमातनोतु मां। पयोधिकन्याभवने वसन्तं वयोधिकं कञ्चन भावयामि रयोत्तरं वेदमयं
मयं यमाहुः जयोदयं येन जना लभन्ते नारायणं यो वहते सरागं साराधिगम्यं सुधिरो वदन्ति आराधितो यः सदने रमायाः पारायणं तस्य करोमि नाम्नां पयोधिकन्या सदने विभान्तं वयोधिकं कञ्चन भावयामि अयोधिको येन भवेस्मिन् भयोदयः कोऽपि कदापि न स्यात् वातस्य जेतुर्विहगेश्वरस्य तातस्य वाचा करिकूर्म भोक्तुः यातस्य नाकं त्वम् अमृतापहर्तुः मातस्य कोऽप्यस्ति समो जगत्यां कारागृहान्तः कलितावतारं वाराणसीदाहकचक्रपाणिं दाराधरं कञ्चन संवहन्तं साराधिकं पक्षिपति प्रपद्ये कारागृहान्तर्जनिमाप्तवन्तं दाराधरं स्वां सगतं वितन्वन् कारागृहान् मां भवनामधेयात् वीराजराड् विष्णुपदे विदत्तां वश्यो विष्णुर्यस्य गुणौघैः नश्यत्यंहो यस्य दृशा नः भ्रश्यन्त्सवो येनां हीनां पश्यत्वस्मानेषु कटाक्षैः वञ्चुलवल्लीनायकवाहम् अञ्जनसंवितविग्रहवर्णं मञ्जुलराजतकवचं वन्दे रञ्जितसेवकमानसनेत्रम् परस्य पुंसः प्रणयैकपात्रं पयोधिजापत्तन क्लप्तवासः पदोदरप्राणगणापहारी पतङ्गराजः परितः स पातु पदे पयोदे प्रियकन्यकायाः पदाब्जसञ्चारपवित्रे तिस्मिन् पदोदरामोदविहारहारी पदे पदे सम्पदमातनोतु पद्मानिवासः सदनः परमस्य वाहः पक्षानिलक्षपितपन्नगराजराजिः पाकारि सैन्यपरिभावुकवीर्यलेशः पत्यानि मे दिशतु पत्ररतावतंसः पातालान्तः प्रविष्टो भयवरमधिकं वर्धयन् पन्नगानां पद्माकान्तं वहन्तं पति सति मरुतां पश्यतामक्षिजाते पातो मोदाभिजातं किमपि विगलितं चालिदागं वितन्वन् पद्मा सद्याभिरामः पतगपरिवृढः पातु पाषाणवर्ष्मा पारम्यस्यैकपात्रं रभसगति जुषां पन्नगप्राणहारी पारापेतागमात्मा प्रणतजनमन चिन्तार्थप्रदाता पातो जाक्षस्य वाह पतगपरिवृढः पातु मां पापबृन्दात् पारावारात्मजाता सदनपुरवर श्रीगृहे राजमानः जातो वातोऽनुगन्तुं यमिह गतिपते नो मनागप्यलं सह जाये रुद्रासुकीर्ति घटितविघटिते ह्यश्यतो येन शीघ्रं जालं पापस्य मेलं हस्तु स भगवानण्डजानां प्रदानो जानक्यानन्द दशश्रीरघुकुलजमने जीवितस्य प्रदाता उपलवपुषमीडे नायकं पक्षभाजां विफुलमुबलमस्मिन्नन्दिरा मन्दिरेणः उबललितनिदानं श्रीपवर्गाधृताख्यं कमपि बहुविचित्रं स्वापवर्गप्रदं तं विनतात्मभवो विनतादरवान् बिह्यतिं दत्ते तदिदं युक्तं सुरसस्सुतरां सुरसात्मभावान् हरतीत्येतद्भाति विचित्रं पतङ्गराजफलदोनतानां बलिष्ठदुर्यो भगवान् महात्मा पवर्गहद्योऽपि विपापवर्गोऽप्यपवर्गदायी विनतानन्दन सुरसाभूहर सुरसाभूसुख कमलावेश्मणि कमलावेश्म च वसता वहता भवतास्मि सुखे शम्पारं रमा यस्य स कालमेघः संसत्यजस्रं यमिमं वहन्तं शङ्काकुलं सर्पकुलं स तन्वन् शन्नशकन्तः परमस्तनोतु शकुन्तला यत्कुललालितासा शशाङ्कदर्पं मुखतो हरन्ती शशाङ्कवंशस्य ददौ प्रकाशं शकुन्तराजस्य तनोतु शं नः श्रुतिस्वरूपे त्वयि सन्निविष्टः श्रुतिनिनादैः सुखयत्युदारैः श्रुत्येकगम्यन् कलयन् रातीन् श्रुत्येकगम्यस्वमान् विदत्ते अंसे स्थितस्य पुरुषस्य परस्य कान्त्या अम्बोधवन् किमिह भासि शिलागरुत्मन् अस्याङ्कि जासरिदु पावृतवत् किमेवम् अत्रासि तद्रज्जत कञ्चु
कं संवृताङ्गः वाराशिकन्या सदनेति मान्यं वासं भजन्तं विहगादिनाथं वाचाम्बरे देहि नमामि हीनैः वाहं हरेरन्तरहं वहामि शशाङ्कसहजागृहे शमितसर्पलीला रसः शटारिमुखसूक्तिभिषत्तशः आदरात् कीर्तितः शतक्रतुशरेष्वहो शलभतां दिशन् तेजसा शमत्रमयि सन्नते शरणमागते पुष्यतु शशिभगिनी शरणगतं शरणममुं तमहमगं शमितमहाफनिललितं शतमुखभूषुभविजयं शर्वमौलितटनीतटनृत्यत् शर्वरीशभगिनी शरणस्थं सर्ववाञ्छितकरं विहगेन्द्रं सर्वलोकपतिवाहमाश्रये सुपर्णं सुशाङ्गं सुरोगाभिनन्दं सुपक्षं सुपुष्टं सुमेरो सपक्षं सुताया सुदाब्दे सुगेहे वसन्तं सुखं प्राप्तुमाप्ता सुतं कश्यपस्य सरस्वतीभिः सततं स्थिताभिः सम्पूर्णसर्वावयं सुपर्णं सरोजवासा सदने वसन्तं समाश्रये सारसनेत्रवाहं सुरपतिपृतनादून न पटुन्ना सुतनोर्भिनता संज्ञावत्याः सुतैति जगति प्रतितेनाहं सुखमिह निखिलं प्राप्त सत्यं सुरासुरानन्दित विक्रमौघं सुकीर्तिलीलारसनिवृताङ्गं सुधाब्धिकन्या सदनाङ्गनस्थं सुतं प्रपद्ये विनताङ्गनायाः सुधाम्बुधि सुतागृहे सुरपतेश्च मूत्रासदः सुधाकलशहारकसुमशरस्य वाहपितुः सुधीमणिभिरर्चित सुभगनीलमेघप्रभः सुपर्णैः मानसे सुखदयेतु वासं सदा रमारमणवाहनं रणजयश्रियां सेवितं रवेः रतकसोदरं रघुपतेः रणे रक्षकं रमासदनवासिनं रयजिताञ्जनारञ्जनं रवेन कृतमङ्गलं रतमनाहं भावये शतदलशरणायाः सद्म सम्भूषयन्तं शतदलकुसुमाक्षं शार्गपाणिं वहन्नः शतमकमणिनीलसार्वभौमः खगानां शतमखसहजातश्रीसुख्यत् पातु पापात् कल्लोलिनी कामुककन्यकायाः कान्ते निशान्ते कलयन्निवासं काकोदरत्रासद कूजितो नः करोतु कं कश्यपपुत्ररत्नम् अथ चतुर्थः चमत्कारविहारः चक्षुश्रुतीनां चरमां दशां य नासानिजाग्रेण सृजत्यजस्रं स वैनतेयः श्रुतिबृन्दरूपः श्रुतिरुतैस्तैः परितः पुनातु बटतरु महाशालालग्रान् मुनीनभिरक्षितुं गरुडभवता चुच्छुनेन्नाप्यहो यदनुष्ठितं तदिह भगवद्भक्तपान्ते ममोदितमागसं निचयमखिलं दूरीकर्तुं चारित्रमलं वृषम् उपरो भगवानिह भाति हरिः कमलासदने स भवान् हि तत् उपलाकृति तामधिगत्य पराम् उपकाररतिं कुरुते नितराम् सौक्ष्म्यात् पश्यति सर्वमत्र परितः श्रीमान् मुनिः कश्यपः तस्यायं तनयो नगो विनतया सत्या स्वकुक्षौ धृतः तस्मात् सौक्ष्मविलोकनेति निपुणः श्रीवाहकोऽयं हरेः सौक्ष्म्यं सौतु मनस्य मुष्य सततं धर्मस्य पक्षीश्वरः आकाशे किरणैर्नवैः समुदितैर्सूर्यस्य हेमायिते वृक्षाग्रैर्मृदुना निलने चलितैः संवीजिते चामरैः मेघानां शकलैः गतागतियुतैः सम्भूषिते राजतैः हंसाग्रे कलयन् गणं कमापितं पच्चीश्चराग्रे भव यत्पातालगता हि स सञ्चयफनसम्बोधिनासाग्रतः निर्धूतानत पापराशि निगमस्तोमस्य दिव्याकृति छन्दोद्दाम सुधाम सारथिं मणेर्य भ्रातृत्रामस्थितं तल्लक्ष्मी सदने समर्चितपदं तेजो ममास्तु श्रिये सुगन्धगिरिमस्तके मधुरवञ्चुल साम्युतं विलोचन विनोददं विनमदिष्टसन्धायिनं सदा मनसि सादरं नयनयोश्च कुर्वन् श्रुतौ सहस्रनयनोपलाकृतिरयं जयत्यण्डजः हंसेकं सरिपुः वहन्तममृतं हस्ते प्रशस्तामृतं नासाग्रेण सदा
विभिन्नभुजगं श्रीगेहे गेहस्थितम् इष्टानानतसञ्चयेषु ददतं तं पक्षिणामीश्वरं स्वान्ते सन्ततमादरेण कलये वेदोगसद्विग्रहम् आकाश आस्ते स यदं स देशे शाखाः समा यस्य वसन्ति देहे पक्षीश्वरोऽयं परमात्मुतात्मा करोतु कल्याण परम्परां नः कमलाभवने कमनीयतमे मणिमुक्ताभिदत्त दत्तटिनी तटगे मणिराजनिभं महनीयतमं पतगप्रवरं भरदं वरये तुरगान् सवितुर्नयत सहजम् उदरादुदितं विनता सुतनोः उरगानुदरे कलयन्तमहं पतगाधिपतं सततं कलये पक्षी कोऽपि वराक एष वदतु स्वैरं ऋतैश्शोभनं यद्वा शोभनमत्र कानुगणना चिन्तात वा कामम लक्ष्मीमन्दिरमन्दिरेति महिते सम्पूजिते सन्ततं पक्षीन्द्रे त्वयि मङ्गलैकनिलये मन्मानसे जागृति रक्षां पक्षिपते गजस्य कलयन् अंसे त्वदीये स्थितः तेने कर्षणमत्र तत्र भवतः खेदाय किं नाभावत् मोदायैव यदार्थरक्षणकृते वेगोऽस्य मान्यो गुणः तेनैवास्य पदाम्बुजेऽस्मिन्नितरां दास्यां गतो निवृतः प्रालेयाहार्यकन्या परिबृढधनुषि ज्वाविमुक्ते रुजत्वं प्राप्ते बाणे त्वया तो पतति भगवतः पादमूले मुरारेः भक्ते सक्ते मृदङ्गे नतशिरसि ततो हन्त गङ्गाधरेऽस्मिन् अस्मत् स्वामिन् गरुत्मन् त्वमसि यदुपतेः सस्मितप्रेम पात्रम् श्रीमान् मञ्जुलवल्लिका परिबृढः सौगन्धिकान्ध्रेपतिः तिष्ठन् श्रीमणिकैमौक्तिका परिसरे रम्ये विचित्रेऽत्र वै पश्यंस्त्वां चतुराननेन चतुरो वेदान् मुदादीतिना दातुं किमवयोरुदीतहृदयो बाहृदयं तत् ददौ आनीते भवता विरोचनकराद्वाज्रे किरीटे तदा मुक्तं मौक्तिकमेकमग्रसरिति श्रीबासुरं मार्गितुं हस्तौ द्वौ प्रसुप्तौ विधाय सफलौ साञ्चादितुं तन्मणिं हस्तावेव नहीति किं नु कथयन् स्वामी द्विहस्तोऽभवत् उपलाकृतिमुत्पलेन तुल्यं रजताच्छदभूषिताङ्गजातं नभसासितमेघजालभाजा समतामितमाश्रयेण्ड जातं त्रयी मूर्तिस्त्वं मम च स भगवानम्बरमणिः त्रिधाम्नो धाम त्वं मम च स रति नाम सदनं तथापि त्वत्प्राप्तो चकितो दुर्यगुणधीः इति भ्रात्रा मन्दस्मितमधिगतः पातु खगराट् शाखाभङ्गाद्वट परिह्यति क्लप्तवान् किं त्वमेतत् ज्ञात्वा रुद्रो वटतरुतले नर्तनं संविदत्ते यत्राभूवन्नुरगा निवहा निर्भयाङ्गलग्रा नूतानूद्यन्मणियुतफनालोकदूतान्धकाराः लक्ष्मी सद्म भवान् वहन् विहरति श्रीमन् पतङ्गप्रभो लक्ष्मी सद्म च सत्वदं वहति यत्त्वां तेन विद्योतते यरस्त्वं नाम वहन्त्यो भुवि जनः तं चावहन् यो जनः लक्ष्मी सद्य स एव सर्वभुवन श्लाघ्यो भवेन् मानवः पुराणपुंसो वहनं वितन्मन् वयोधिकः सन् विनतात्मजातः दुषन्मयो दण्डधरोऽस्त्यहीनां स्थितिं गतः क्षीरदि भूगृहान्तः सहोदराया सदने सुधांशोः सूर्यस्य सूतस्य सहोदरोऽयं सर्पेन्द्रसन्तानसमाप्तिशासः समे समां सम्पदमातनोतु रुद्रेण सत्यं भगिनीः दत्ता निजाङ्गभूषा गणरक्षणार्थं रुद्रा हि सेयं तव नायिकायत् विहङ्गराजेति वितर्कयामि भुञ्जन् भुजङ्गानुपवीतभूतं भुक्तौ तु तेषामपवीतभूतं तं ब्रह्मसूत्रं च समीक्ष्य सर्पं मन्तानशैलस्मरणं विदत्से कार्कोटहारः कबलीकृतानां कुक्षिस्थितानां भुजगोत्तमानाम् आश्वासनार्थं तव नाभिरन्ध्रं विशन्निवाभाति तदन्तिकास्यः चरति गगने त्वयं सस्तं विदाय रमाधवं तपति तपने तच्च तत्रं गतस्तव पाणितः तव कटकतां यातशेषः फणागणविस्तृतः तव च हृदयं न सर्वेषां दिनोति फणीश्वरः स्वामिन् मञ्चुरवल्लिकेन भवता नाभिष्कृता बाहवः
चत्वारोऽत्र भुजद्वयं पुनरिदं चक्राय शङ्काय च कान्ते भक्ततमो मम प्रियसुहृत् मद्वाहनेन्द्रोवरः बाहुद्वन्द्वयुतो ममापि तदलं स्वामिन् नमस्ते नमः। भुजगाभरणो न दूर्जटिः कमलावासगतो न विश्वसृक् नवमेघनिभो न माधवः क इतिहास्मिन् वक्तुमीश्वरः कमलालय मातनोद्यतः वहते तं कमलालयं नतः भुजगाभरणः प्रमोदत्ते भुजगान् हन्ति च कोन्वयं पुमान् भुजगाभरणः कमलालयगो नवमेघनिभो यदयं तदयं त्रिभिरपि देवैः स्वयमुदितोऽभूत् त्रिभिरपि वेदैः कोऽपि पुमान्नः केतुवाहनतयैव मित्रता सावयोस्तदिह साप्यहीनता तेन शेषफणिराजमित्रता वैनतेय तव भातु सन्ततम् इत्यवेत्य भगवन्मतं स्थितं शेषतां वहति शेषवद्भवान् शेष एव तव सोऽहमित्यतः मामशेषपतगेश्वरोऽवतात् भुजान्तरविभूषणं भगवती पयोदेस्सुता भवानपि च वाहनं भगवतोऽस्य विष्णोरिति वदन् किल पदे पदे वकुलभूषणः सादरं भजत्यमितभक्तिदेहि निजवचन सुधाराशिभिः विष्णुं वहन् विष्णुपदैकलोलः रुद्रानुकूलः कमलालयेऽपि भक्त्या महत्या सततं निविष्टः त्रिमूर्तिहद्यः श्रुतिमूर्तिरिन्धे अथ पञ्चमप्रार्थनाविहारः पक्षिराजविनतात्मजसेवा विक्षिपत्य गततिं विनतानां सुचितिसुकृतभूरिफलानाम् अक्षिमत्सुतमनेः सुखी कुर्यात् पक्षिराजभुजगेश्वरालये भक्षितामितभुजङ्गसन्तते रक्षितानगवटस्थसन्मुखे स्वच्छिमध्वरममुं सुतं कुरु नेत्रं हि गायत्रमुशन्ति यस्य नेत्रं खगानां परमं यमाहु गात्रं यदीयं कनकाभूदृश्यं नेत्रं सपुत्रस्य सुखी करोतु अच्छौहिनीयेन हतासुराणां कुक्षौ कृते बेश्वर कञ्चपेन सक्षौमसंवीतत तनुर्गरुत्मान् अक्षोगमास्माकमगात् पुनातु पक्षीन्द्रलक्ष्मी सदनो बलाढ्य पक्षेण निर्धूत विपक्षजात पक्षं मदीयं विजयेन युक्तम् अक्षीणधर्मं दयया विधेयाः अतिकुटिलगतिसन्नात्मन छादनार्थं विशति किमपि रन्ध्रं हन्त वक्त्रेण घोरं भमति विषमपि स्वयं सर्वदा गूढवृत्तिः विमतैः ममायं शिक्षयेमं खगेन्द्र पद्मानिधिं वहसि पद्मपलाशनेत्रं पद्मानिधौ विहरसे नगरेऽप्युमुष्मिन् पद्मानिधौ मयि विधाय तथा प्रसादं पद्माप्तसूतसहजावः सादरत्वं पद्मालये पुरवरे पतगेन्द्र तिष्ठन् पद्मालयं श्रुतियुगं श्रुतिरूपतन्वन् पद्मालयं वहसि पद्मपलाशनेत्रं पद्मालये मयि च मन्दमतो प्रसीद पदान्यासक्रान्तत्रिभुवनमिमं वेङ्कटपतिं पदन्यासं कुर्या मम करयुगे शेषगिरिराट् पदान्येवं मन्त्रे परिविरचयन् पत्ररतराट् पदं शेषार्धे मे व्रणा विरहितं तत्सुखयतु श्रीमन् पन्नगसार्वभौमनगरे श्रीदेवनाथान्तिके नासाग्रेण नदीं हि तादृशरसां यद् भवान् निर्ममे तद् वन्मत्सुहदो ह्यदो हितरसां वाचं करोतुन्नतां येनोपैति मृदं मदीयगृहिणी तत्तादपादा अपि स्वामिन् पक्षीश्वरास्मिन् कुरु मयि करुणामीश देतन्ममालां येन स्युस्ते भुजङ्गप्रमुखविषधराः गोचरा नाक्षिमार्गे क्षेमो भूयः कुटुम्बे स्वयमतिमहितो वर्धमानो मम स्यात् श्रीमन्नारायणोऽपि स्वयमति कुतुकी स्वयमात्के सदा स्यात् भुजङ्गपाशं किल मोचयित्वा भुजायुगी पञ्चरगः करारेः भुजा स्वतुण्डेन भुजङ्गमानां भुजादिकं रक्षतु मामकीनं सूतस्य वाहसुरनाथसूनोः सूतस्य सूरस्य सहोदरो यः सूतस्य कस्यापि सूतस्य सूनुः सूतस्य मे भातु मनोरथस्य सरोजवासा सदने वसन्तं सरोसमाच्छिन्न सरीसुभौगं सरोगमेत
समाहितं सुखिनं विधातुं सरोमहर्षं शरणं प्रपद्ये श्रीनिवासकविताल्लजक्लुप्तं श्रीनिवासवसते पतगेन्द्रो श्रीनिवासशतकं पठितं चेत् श्रीनिवासशतकं प्रददाति इति क्षेमकारिशतकं समाप्तम्।